योगो योग विदामनेता प्रधान पुरुषेश्वरः नारसिंहव पुष्ट्रीमान केशव पुरुषोत्तमः सर्व शर्व शिवस्तान भूता दिर्मिधिर प्रभव प्रभुरीश्वरः स्वयं बुष्णंबु पुष्कराक्षो महास्वनः अनाधिनि विधाता धातुरुत्तमः अमेयो विश्वकर्मा पद्मकर्मा मनुस्पा ध्रुव अग्राह्य कृष्णो कृष्ण लोहिताक्ष प्रतर्धन प्रभुतस्तकुब्धा पवित्र मंगल परम ईशान प्राणद प्राणो श्रेष्ठ प्रजापति हिण्यगर्भो भूगर्भो माधव मधुसूदन ईश्वरो विक्रमी धन्नि मेधावीविक्रमक्रमः अनुत्तमोऽधुरादर्श कृतज्ञकृतिरात्मवात् सुरेशरणम् विश्वरेता प्रजा भवः असंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिसर्वाधिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुननासत्या समात्मा संमितः समः अमोघापुंडरीका शो विश्व कर्मा विश्व रुद्रो बहुशिरा बब्रु विश्वयोनि शुचिष्ठवाहा अमृतशाश्वतस्तारमुद बरारोहो महातपाहा सर्वगासर बविद्वारु वेदो वेदविदव्यंगो वेदांगो वेदां भोवेदविद कवि ही लोकाद्यक्ष सुराद्यक्षो चतुरात्मा चतुर्व्यूहा चतुर्द्रंष्टर्भुजः चतुर राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदा द्विजः अनघो विजयो जेता विश्वयोनिपुनर्वसुः उपेन्द्रो वामनप्रांशुरमोगशुचिरुर्जितः अतीन्द्रसंग्रहः सर्वो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर महावीर्यो महाशक्तिर महाद्युतिः अनिर्देशो श्रीमान् नमे आत्मा महाद्युतक महेश्वासो महीपर्ता श्रीनिवासस्तताम् गतिः अनिरुद्ध सुरानंदो गोविंदो गोविदाम् पतिः मरीचिर्दा मनोहम्सा सुपर नोपुजगोत्तमः हिरण्यनाभस सुतपा पद्मनाभ प्रजापतिः अमृत्यु सर्वदिक्सिम्हा संधाता संधिमान स्तिरहा अजो विद्म शरण शास्ता विशुतात्मा सुरारिह गुरु गुरु सत्य सत्य पराक्रमः निमिषो निमिषस्रद्वि वाचस्पति रुदारदीहि अग्रणी ब्राह्मणे श्रीमान न्यायो नेता समीरणः शास्त्र मूर्धा विश्वात्मा शास्त्राक्ष सहस्रपाद आवर्तनो निवृत्तात्मा समृत संप्रमर्दनः अह संवर्तको वह निरलोधरणी दरः सुप्रसाद प्रसन्नात्मा श्ट सिध्धा विश्व दृग्विश्व विभु सत्कर्ता सत्कृत साधु जनु नारायणो नर असंख्येय प्रमेयात्मा विशिष्ट शिष्ट शुचि सिद्धार्ता सिद्ध संकल्प सिद्धि सिद्धि साधन वृषा हि विष्णु वृष पर्वा वृषोदर वर्धनो वर्धमानश्च विविक्त श्रुति सागर सुभुजोतुर्धरोवाग्नि महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूप श्रीविष्टप्रकाशनः प्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्रश्चन्द्रां शुल्पातिः अमृतांशुभोभानुशशबिन्दुसुरेश्वरः औषधं जगतस्ये तु सत्यधर्मपराक्रमः भूतभव्यभवन्नाता पवनः पावनो नलः

स्कन्दस्कन्दधरो वरदो वायुवाहनः हनः वासुदेवो बृहद्पानुराजिदेव पुरन्दरः अशोकस्तारः अनुकूलशतावर्ता पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशीर महर्जितो वृद्धात्मा महाक्षोगरुडध्वजः अतुलशरभो भो भीमा समयज्ञो हविर्हरिः सर्व लक्षण लक्षण्यो लक्ष्मी वांसमिति जयः विकशलो रोहितो मार्गो हेतुर्दा मोदरसह महीदरो महाभागो वेगवादमिता शनम उद्भवक्षो बणो देव श्री गद््वा परमेश्वरः करणं कर्ता विकर्ता गहनो भूः यवसायो व्यवस्थाना संस्थानस्थानो ध्रुवः परर्ती परमस्पष्ट सुष्ट रामो विरामो विरजो मार्गो नेयो, नेयो श्रेष्ठो धर्मो नीरशक्ति धर्म वैकुण्ठपुरुषप्राणप्राणदो अपहृदप्राणदप्रणवप्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुदोक्षजः ऋतुः सुदर्शनकाला परमेष्टिपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तभिष्टो भूधर्मयूपो महामकः नक्षत्रणे निर्नक्षत्री क्षमक्षामसमीहनः यज्ञयुज्यो महेज्यस्य कृतुसत्रां

सन्धो दासा दास्यात्मतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महो दधिशयोन्तकः अजो स्वाभाव्यो जिता मित्रप्रमोदनः आनन्दो नन्दनो न सत्यधर्मात्रिविक्रमः महश्रिकपिलाचार्या कृतज्ञो मेधिनी पतिः त्रिपदस्त्रिदशाध्यक्षो महाशङ्खकृतान्त महावराहो गोविन्द सुषेण कनकाङ्गतिः गुह्यो गभीरो गहनो गुप्तश्चक्रगताधरः वेदास्वाङ्गोचितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान्भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुधन्माकण्ठपरशुर्दारुणो द्रविणप्रतः दिवस्प्रसर्वदृग्व्यासो वाचस्पतिरयो निजः

श्रीधर श्रीकरश्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वगशतानन्दो नदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्ण सर्वतस्यक्षुरणि शशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अचुष्मानर्चितकुम्भो विशुद्धात्माविशोदनः अनिरुद्धो प्रतिरतः प्रद्युम्नोमित विक्रमः कालनेमिनि त्मा त्रिलोकेश केशवकेशिहा हरिः कामदेव कामपाल कामी कान्तकृतागमः अनिर्देश गुरुविष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतुर् यस्तव प्रिय स्तोत्रम स्तुति स्तोतारण प्रियः पूर्ण पूरिता पुन्या पुण्य कीर्तनायह मनोजव स्थिरत करो सुरेतो वसुप्रदः वसुप्रदो वासुदेवो असुर वसु हवि हविहि सदगति सप्रति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सर्णी वातस्यम नः भूता वासो वासुदेव सर्व वासुरयो दर्पः दर्पदो अनेकमूर्तिरव्यक्त दृक्तो दुर्दरोतापराजितः विश्वमूर्तिर्मूर्तिरमूर्तिमाक्क किं यत्तत् परमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत् सलः स्वर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहाविषमशून्यो धृता शिरचलश्चलः अमानी मान दो मान्यो लोक स्वामी त्रिलोक सुमेधा वेद जो सत्य मेधा दरा दरह तेजो वृषो जुज दरह सर्व शस्त्र वृतां वरह प्रग्रहो निग्रहो नग्यग्रो नैक गदा द्रजह चतुर मूर्तिष्ट तुर्बाहु चतुर व्यूह चतुर गतिही चतुर आत्मा चतुर भाव चतुर वेद विदेक समावत्तो निरत्तात्मा दुर्जयो दुरतिक्रमह దుర్లమోదుర్గమోదుర్గో దురావాసోర శుభాంగోససారంగుతుర్ధనకర్మాసుననాభస్సులోచన అర్కో జయంతసర్వ విజయ స్వర్ణబిందూరక్షోభ్య సర్వేశ్వరేశ్వర మహారథో మహాగత్ మహాభూతో మహాని

अदृतस्व धुतस्व्याघुंशोवशमर्धन भारभृत्किथ योगी योगी शर्पा मद आश्रम श्रम नाम सुवर्ण वायुवाहन धनुरोधुर्वेदो दंडो दस यहां सत्पवान्सातिगत सत्या सत्य पराए न अभिप्राय प्रियारोधा प्रय प्रतिवर्धन हा विहा ऐसा न त्रिजोति सूरचेंद्रुतबुद्धिविभु सूर्य प्रविरोचन सोला सभितारा विरोचन हा अनंतोहु तबुपोका सुकदोने कजोग्रज हा अनिर्मिनस सगामशी लोका रिश्ता न सनातनातन तम कपिल कपिल व्यय स्वस्ति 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 दक्षिण अरौद्र कुंडली चक्री विक्रम युजित शासन शब्दातिग शब्द सहरी कर अक्रूर पेशलो दक्षो दक्षिण क्षमण वर विदत्तमो वीत भय पुण्यश्रवण कीर्तन उत्तारणो दुष्कृति पुण्यो दुस्वप्ननाशन वीरहारक्षणः सन्तो जीवनरूपोऽरश्रोगवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुगु ओ लक्ष्मी सुमिरो रुचिराङ्गतः जन नो जन भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजागरः

वनमालि गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालि गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमालि गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमैति श्री श्रीकृष्णापण धन्यवाद